Yes. वायुमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। स्त्री प्रत्यय प्रकरणे अस्वांग पूर्वपदात् वा इति सूत्रस्य विचारः चलति। अस्वांग पूर्वपदात् वा इति सूत्रं तत्र सूत्रस्य सामान्यतः वृत्तिः मया ह्यः कथिता। अस्वांग पूर्वपदात् वा इति उक्तं तत्र न स्वांगं स्वस्य अंगं स्वांगं न स्वांगम् अस्वांगम् इति अस्ति। अस्वांगं पूर्वपदं यस्य तत् इति अस्वांगपूर्वपदम् इत्यपि भवति। तदनन्तरं तस्मात् इत्यर्थे अस्वांगपूर्वपदात् इति विग्रहवाक्यं कर्तुं शक्नुमः। अस्वांगं पूर्वपदं यस्य तत् तस्मात् इति अस्वांगपूर्वपदात् इति बहुव्रीहिरपि भवति। तर्हि एवमस्ति। अत्र कर्मधारय समासः एव स्वीकृतः अस्ति इति दृश्यते। यदा भाष्ये तथा दृश्यते। तर्हि एतावत् मया प्रतिपादितं तस्य सूत्रार्थः तु तत्र दत्तः अस्ति। सूत्रार्थः तु अस्माभिः ह्यः सूत्रार्थविषयेपि चर्चा कृता। केवलम् उदाहरणस्य कृते एव वयं स्थापितवन्तः। अस्वांगपूर्वपदात् वा तत्र अन्तोदात्तात् त इति अनुवर्तते इति उक्तम्। तदनन्तरम् अस्वांगपूर्वपदात् अन्तोदात्तात् तान्तात् बहुव्रीहेः स्त्रियां वा नीष् प्रत्ययः भवति इति। तदपि एतद् उक्तं पूर्वेण नित्ये प्राप्ते। तत्र पूर्वेण नित्ये प्राप्ते विकल्पो उच्यते इति अस्ति। अत्र शार्ङ्गजग्धी शार्ङ्गजग्धा इत्यादि पलाण्डुभक्षिति इत्यादि उदाहरणानि सन्ति। तर्हि सुरापीति इति सिद्धान्तकौमुद्यां सुरापीति इति उदाहरणं दत्तमस्ति। अन्तोदात्त अस्वाङ्गपूर्वपदम् अर्थात् तत्र पूर्वपदं स्वाङ्गं न स्यात्। पूर्वपदं स्वाङ्गं न स्यात्। तर्हि अस्वाङ्गपूर्वपदात् अन्तोदात्तात् अन्ते उदात्त स्वरः स्यात्। अन्तोदात्तात् तान्तात् तत्र किं भवति बहुव्रीहेः स्त्रियां वा नीष् प्रत्ययः भवति इति उक्तं। स्त्री प्रत्ययः भवति इति उक्तं। तर्हि पूर्वसूत्रेण नित्ये प्राप्ते विकल्पार्थमिदम् इत्यपि उक्तं तत्र। तस्य सिद्धान्तकौमुदीं प्रति गच्छामः। सिद्धान्तकौमुद्यां तत्र पश्यतु पूर्वेण नित्यं प्राप्ते विकल्पोऽयम् एतावदेव दत्तमस्ति। कारणं तत्र स्पष्टता अस्ति इति कृत्वा तत्र एतावदेव उक्तमस्ति। तावदेव तत्र वक्तव्यमस्ति। अस्वाङ्गं यत् पूर्वपदं वयं मनोरमां पश्यामः। मनोरमातः किञ्चित् विस्तरेण वयम् अर्थं द्रष्टुं शक्नुमः। अस्वाङ्गं यत् पूर्वपदं तस्मात् परं यत् तान्तं तदन्तात् बहुव्रीहेः ङीष् वा स्यात् इति सूत्रार्थः।
एतत् किञ्चित् योग्यमस्ति। अर्थात् वयं किञ्चित् अवगन्तुं सरलमस्ति। किमस्ति? अस्वाङ्गं यत् पूर्वपदं तस्मात् परं यत् तान्तं तदन्तात् बहुव्रीहेः तत्र किं भवति? ङीष् वा स्यात् इति तत्र सूत्रार्थः। इति सूत्रार्थः भवति। राइट? उदाहरणं पश्यामः। एतावदेव तत्र वक्तव्यमस्ति। एतत् सर्वं ह्यः मया गतवर्गे मया प्रतिपादितः। तर्हि तावदेव अस्ति। उदाहरणमस्ति। तत्र एतस्मिन् विषयेपि चर्चा अस्ति। तत्र कर्मधारय समासाश्रयेण इहापि तथा व्याख्यानम् उचितम् इति तत्र अस्ति। तत्र एतदस्ति। अर्थात् यद्यपि अस्वाङ्गं पूर्वपदं यस्य तस्मात् तान्त बहुव्रीहेरित्यपि व्याख्यातुं शक्यम्। इत्युक्ते तत्र अस्वाङ्गं पूर्वपदं यस्य इति बहुव्रीहिसमासे एतस्य व्याख्या। तथापि उत्तरसूत्रे अस्वाङ्गपूर्वपदात् इत्यनुवृत्तस्य कर्मधारय समासाश्रयणात् इहापि तथा व्याख्यानम् उचितम् इति। अर्थात् उत्तरसूत्रेपि किमस्ति? अस्वाङ्गपूर्वपदम् इति अनुवृत्तमस्ति। तत्र कर्मधारये अस्ति। तेन कारणेन अत्रापि कर्मधारयः एव योग्यः इति एक सामान्य विवरणम् अस्ति। तत्र तदेव अहं पूर्वम् उक्तवान्। अत्र उभयदापि विग्रहवाक्यं कर्तुं शक्यते। अर्थात् कर्मधारय समासः अपि भवितुमर्हति, बहुव्रीहिसमासः अपि भवितुमर्हति। परन्तु उत्तरसूत्रनिमित्तम् अत्र कर्मधारयः एव अपेक्षते इति तत्र उक्तम्। तदनन्तरं पुनः अग्रे अनन्तरं पूर्वोक्तसूत्रस्य पूर्वेण उक्तस्य किमुक्तं विकल्पः क्रियते अत्र इति तत्र विवरणमपि तत्र दत्तमस्ति। तदेव पूर्वेण नित्ये प्राप्ते विकल्पोऽयम् इति तत्रापि तस्यापि विवरणं दत्तमस्ति। तावदेव तत्र विवरणं कर्तव्यमस्ति। अनन्तरं अनन्तरम् उदाहरणमस्ति सुरापीति इति उदाहरणं। सुरापीति इति उदाहरणमस्ति। सुरापीति इत्यस्य किम् अस्ति? तत्र सुरापीति इति सुरा पीता यया, सुरापीता यया इति तत्र सुरा पीता यया इति विग्रहम्। इति तस्मिन् विग्रहे सुरापीता यया इति बहुव्रीहिसमासः। अत्रापि पीतशब्दस्य तत्र निष्ठाप्रत्ययान्त पीतशब्दस्य परनिपातः भवति सुपीतासुरा, पीतासुरा यया इति पीतसुरा इति भवितव्यं। परन्तु अत्र तथा नास्ति। तत्र पीतशब्दस्य परनिपातः अस्ति। परनिपातः अस्ति इति कृत्वा सुरापीतशब्दः अस्ति। अनन्तरम् अन्तोदात्तः अपि भवति। तत्र इदम् उदाहरणम् अन्तोदात्तम् अस्ति। तत्र वयं जानीमः जातिकालसुखादिभ्यः इति सूत्रं। ह्यः अपि अस्माभिः इदं सूत्रं चर्चितं। जातिकालसुखादिभ्यः इति सूत्रं। तेन सूत्रेण अत्र अन्तोदात्तः भवति। अन्तोदात्तः भवति। अन्तोदात्तः भवति इति कृत्वा तत्र किं भवति? बहुव्रीहिसमासः। अनन्तरं पुनः किं किं निमित्तमस्ति? अकारान्तः। तदनन्तरं पुनः किम् अस्ति? एतानि सर्वाणि लक्षणानि अत्र भवन्ति। तान्तशब्दः एतत् सर्वं भवति तत्र। अनन्तरं किं पूर्वपदं स्यात् इति उक्तं? तत्र अस्वाङ्गं पूर्वपदं स्यात्। अत्र पूर्वपदं स्वाङ्गं नास्ति। सुरा इति स्वाङ्गं नास्ति। तर्हि वयं किञ्चित् इदानीम् उदाहरणं प्रति गच्छामः। तत्र सुरापीतशब्दः। सुरापीतशब्दः सुरापीत इति अस्ति। सुरापीत इत्यत्र भवन्तः जानन्ति यथा पूर्वपदम् अस्वाङ्गम् अस्ति। तदनन्तरं तप्रत्ययान्तशब्दः अस्ति। अन्तोदात्तः अस्ति। एतत् सर्वम् आगतं। किं किम् आसीत् अस्माकं लक्षणम्? अस्वाङ्गं यत् पूर्वपदं तस्मात्
परं यत् क्तान्तं तदपि अस्ति सुर इति अस्वाङ्गं पीत इति क्तान्तं तदन्तात् बहुव्रीहिसमासः तदनन्तरं तस्मात् नीष् भवति इति अन्तोदात्तात् इति अन्तोदात्तत्वमपि अस्ति। तर्हि सुरापीत इति शब्दात् विकल्पेन नीष् प्रत्ययः भवति। विकल्पेन नीष् प्रत्ययः भवति तर्हि किं भवति? इ इति भवति। इ इति भवति। इ इति भवति चेत् तत्र सुरापीत इति स्थिते सुरापीत इति स्थिते यस्य इति च इति सूत्रेण तत्र अकारलोपः भवति। तर्हि सुरापीत इति भवति इ इति भवति मिलित्वा किं भवति? सुरापीति इति भवति। सुरापीति इति भवति। तस्मात् सुप्रत्ययः सुप्रत्यये तत्र सुप्रत्ययस्य लोपे सुरापीति इति रूपं भवति। सुरापीति इति एवम् अस्ति तत्र प्रक्रिया एवं। सुरापीति इति शब्दः विकल्पेन अस्ति। वैकल्पिकं रूपमस्ति। यदि तत्र एवं भवति, यदि नीष् प्रत्ययः नास्ति चेत् सुरापीत शब्दात् टाप् प्रत्ययः भवति। सुरापीत शब्दात् टाप् प्रत्ययः भवति चेत् सुरापीत आ इति भवति। सुरापीत आ भवति चेत् सुरापीता इति भवति। सुप्रत्ययस्य लोपे तत्र पुनः सुरापीता इति रूपं भवति। तर्हि अत्र उभयतापि रूपाणि भवन्ति। अत्र नीष् प्रत्यये सुरापीति इति भवति, अनन्तरं टाप् प्रत्यये सुरापीता इति भवति। इति रूपद्वयं तत्र भवति इति एतस्य उदाहरणम्। अन्तोदात्तादिति अस्ति अत्र अनुवृत्ति। अन्तोदात्तादिति किम् इति प्रश्नः। अन्तोदात्तादिति किम्? अन्तोदात्तादिति किमर्थम् इति प्रश्नः। अत्र सूत्रे अन्तोदात्तस्य आवश्यकता का अस्ति? निमित्तेषु अन्तोदात्त इति किमर्थम् इति प्रश्नः। तर्हि तस्य उत्तरं तत्र उक्तमस्ति। तत्र एकं प्रत्युदाहरणं दर्शितं। वस्त्रच्छन्ना इति अस्ति। वस्त्रच्छन्ना इति प्रत्युदाहरणं तत्र दत्तमस्ति। प्रत्युदाहरणं वस्त्रच्छन्ना। तत्र बहुव्रीहेश्च अन्तोदात्तात् इति अस्ति। तत्र तेन अन्तोदात्तादित्यनेन छन्नं वस्त्रं यया सा। छन्नं वस्त्रं यया सा इति बहुव्रीहिसमासः। छन्नं वस्त्रं यया सा इति तत्र निष्ठान्तशब्दः छन्नं। छन्नशब्दः निष्ठान्तशब्दः निष्ठाप्रत्ययान्तशब्दः। तत्र एवमस्ति। अत्र छन्नं वस्त्रम् इत्यत्र आच्छादनार्थः नास्ति। छादनभिन्नात् इति अस्ति। तस्मात् जाति काल सुखादिभ्यो अनाच्छादनात् तः अकृतमित प्रतिपन्नाः इति एकं सूत्रम्। तेन सूत्रेण तत्र किं भवति? अनाच्छादनात् इति तत्र उक्तमस्ति। तेन कारणेन अत्र अन्तोदात्तत्वं नास्ति। सूत्रमस्ति, वयं दृष्टवन्तः ह्यः। जातिकाल सुखादिभ्यो अनाच्छादनात्। पश्यतु अत्र अस्ति अथ वस्त्रच्छन्न इत्यत्र जातिकाल सुखादिभ्यः इत्यन्तोदात्तत्वम् आशङ्क्य निरस्यति। अत्र अन्तोदात्तत्वं न भवति। किमर्थम्? अनाच्छादनादिति। अनाच्छादनादिति तत्र अस्ति। अनाच्छादनादिति छादनभिन्नादिति तत्र उक्तमस्ति। तेन कारणेन तत्र किं भवति? तत्र अनुदात्तान्तत्वं भवति, अन्तोदात्तत्वं न भवति इति स्वरविषयः अस्ति अत्र। स्वरविषय एकक्षणम्।
एक एक निमिषद्वये आगच्छामि। तत्र क्षम्यताम्, एवमस्ति। जातिकालसुखादिभ्यः अनाच्छादनादिति प्रयोगेण तत्र किं न भवति इत्युक्तं, तत्र अन्तोदात्तत्वं नास्ति तस्मिन् उदाहरणे, तस्मिन् शब्दे। तत् अनुदात्तान्त शब्दः अस्ति। तेन कारणेन तत्र अनुदात्तान्तत्वम् अस्ति, अन्तोदात्तत्वं नास्ति। अन्तोदात्तत्वं नास्ति इति कृत्वा तस्मात् शब्दात् तत्र किं न भवति, तस्मात् वैकल्पिक ङित्वं न भवति इति उदात्तं। तत्र तेन किं भवति, तत्र वस्त्रच्छन्ना इति भवति, टाप् प्रत्ययः भवति, तत्र। तर्हि तादृशप्रयोगाः सन्ति। तादृशस्थाने ङीष् वैकल्पिक ङीष् निवृत्तिनिमित्तं सूत्रे अन्तोदात्तादिति शब्दः, तेन अन्यत् तादृशशब्देभ्यः ङीष् प्रत्ययः विकल्पेन न भवति इति तत्र तस्य प्रयोगः। रैट्। तर्हि स्वरविषयः एषः। तेन वस्त्रच्छन्ना इत्येव भवति, वस्त्रच्छन्नी इति रूपं तु न भवति इति एकः विषयः। तदनन्तरं पुनः अपरः विषयः तत्र दत्तः अस्ति, इतोपि एकमस्ति। तर्हि अन्तोदात्तादिति किमर्थम् इति, वस्त्रच्छन्ना इति अनाच्छादनात् इति उदात्तनिषेधः इति, तत् सूत्रं मया उक्तं। तत्र उदात्तनिषेध अनाच्छादनादिति जातिकालसुखादिभ्यः अनाच्छादनादिति, तत्र अनाच्छादनादिति प्रयोगेण अत्र छादनार्थः अस्ति, वस्त्रं छन्नं वस्त्रम् इति अस्ति खलु। तेन कारणेन तत्र उदात्तनिषेधः इति। अत एव पूर्वेणापि न ङीष्, तेन पूर्वसूत्रेणापि, केन पूर्वसूत्रेण, एतेन सूत्रेणापि तत्र ङीष् न भवति। बहुव्रीहेश्च अन्तोदात्तादिति सूत्रेणापि अत्र ङीष् न भवति इति उक्तम्। एतावदुक्त्वा वयम् अग्रे गच्छामः। अग्रिमं सूत्रमस्ति स्वाङ्काच्च उपसर्जनाद् असंयोगोपथात् इति। स्त्रीप्रत्ययानां बहु सूक्ष्मविषयः अस्ति। तत्र यदा वयं पश्यामः, चिन्तयामः एतद् बहु सरलम् इति, तथा नास्ति। यदा सर्वत्र लाजिक् न चलति, यदा एकत्र सुरापीता इति दृष्टं चेत् सर्वत्र छन्ना छन्नी भवति, तथा नास्ति। तथा एतस्य किञ्चित् शास्त्राध्ययनं तु बहु अनिवार्यमस्ति, अन्यथा एतत्तु कार्यं न भवति इति अस्ति। तर्हि अग्रे गच्छामः वयं। तर्हि अग्रिमं तत्र अस्ति स्वाङ्गाच्च उपसर्जनाद् असंयोगोपथात् इति। तत्र विषयः स्वाङ्गविषयः एव अस्ति। वयं तस्य विवरणं पश्यामः। स्वाङ्गात् स्वस्य अङ्गात् स्वाङ्गात् च उपसर्जनात् असंयोगोपथात् इति तत्र चतुष्पदं सूत्रम्। स्वाङ्गात् च उपसर्जनात् असंयोगोपथात् इति चत्वारि पदानि सन्ति अत्र। वा इति अनुवर्तते। अनन्तरं पुनः तत्र बहुव्रीहि इति विषयः अत्र नास्ति। इह बहुव्रीहिरिति न अनुवर्तते इति ध्वनयन् अत्र बहुव्रीहिसमासः नास्ति। कारणम् अत्र तत्पुरुषसमासः भवति, अधिकेषि इत्यादिकं भवति। उदाहरणं तदेव उदाहरणं तत्र दत्तमस्ति। तत्र निमित्तानि कानि सन्ति इति वयं पश्यामः। इति सर्वं निवृत्तमस्ति। बहुव्रीहेः इति नास्ति अत्र,
तान्तात् इति नास्ति, अदन्तात् उदात्तात् इत्यादिकं सर्वं निवृत्तम् इति काशिका। बहुव्रीहेः तान्तात् अन्तोदात्तात् इति सर्वं निवृत्तं। वाग्ग्रहणम् अनुवर्तते। पूर्वसूत्रादपि विकल्पविधिः अस्ति, विकल्पेन ईश् भवति इति वाग्ग्रहणम् अनुवर्तते। स्वाङ्गम् अत्र निमित्तं पश्यामः। स्वाङ्गं भवेत् तत्र, अनन्तरं तद् उपसर्जनं भवति, उपसर्जनं गौणे प्रयोगः भवति, गौणप्रयोगः भवति, गौणप्रयोगः भवति। तत्र किं किम् अस्ति, स्वाङ्गं भवति, अनन्तरं स्वाङ्गात् ङीष्, स्वाङ्गात् ङीष् भवति, स्वाङ्गात् ङीष् भवति। कीदृश स्वाङ्गात्? तस्य विशेषणानि कानि कानि? उपसर्जनात् स्वाङ्गात्, उपसर्जनं भवति, गौणं भवति, मुख्यार्थः न भवति, तत्र मुख्यार्थः न स्यात्, गौणार्थः भवति। तर्हि गौणार्थः भवति, तदेव उपसर्जनादिति संज्ञा, अनन्तरं एतद् विशेषणादिषु उपसर्जनत्वं भवति। तर्हि उपसर्जनात्, उपसर्जनात् स्वाङ्गात् ङीष् प्रत्ययः। अनन्तरं निमित्तं पश्यतु। अनन्तरम् अपरम् एकं लक्षणमपि तत्र दत्तमस्ति, तदस्ति असंयोगोपथात् इति। न संयोगः, असंयोगः, असंयोगः वर्णः उपधायाम् इति असंयोगोपथः इति, असंयोगोपथात् इति। अर्थात् तत्र तत् किं स्यात्? असंयोग उपधा स्यात्, अर्थात् तस्य शब्दस्य प्रातिपदिकस्य उपधायां संयुक्तवर्णाः न भवेयुः, संयोगः न भवेत्, हलोऽनन्तरं संयोगः, अर्थात् हल् द्वयं मिलित्वा न स्यात् इत्यर्थः, संयोगः न स्यात् इति तस्य। तदेव असंयोगोपथात् इति तत्र दत्तमस्ति। असंयोगोपथात् तद् महत्वपूर्णमस्ति। असंयोगोपथात् उपसर्जनात् तथा असंयोगोपथात् तत्र स्वाङ्गादित्यस्य विशेषणं। तर्हि तत्र एवमस्ति, वा इति तत्र अनुवर्तते, अन्यतो ङीष् इत्यत्र ङीष् इति अनुवर्तते। तर्हि एवमस्ति, अचाद्यदष्टाप् इति सूत्रात् अतः इत्यपि अनुवर्तते, अतः इत्यपि अनुवर्तते। तर्हि अतः स्वाङ्गात् प्रातिपदिकात् इति विशेषणं भवति। स्त्रियामित्यधिकारः, स्त्रियामित्यधिकारः, तर्हि तत्र तदन्तविधिः भवति। तत्र एवमस्ति, किम् उदाहरणं पश्यामः, तत्र तत्पुरुषस्य उदाहरणमस्ति, अत्र बहुव्रीहि नास्ति, तत्पुरुष उदाहरणमस्ति, तेन कारणेन बहुव्रीहि नास्ति इति स्पष्टं। किमर्थम् अत्र, किमर्थं तत्र अस्ति उपसर्ज, यत्र संशयः भवति, उपसर्जनादिति उक्तमस्ति खलु सूत्रे, उपसर्जनादिति अस्ति, उपसर्जनादिति अस्ति चेत् अस्माकं मनसि स्पष्टं तत्र भावना भवति अत्र बहुव्रीहि समासः भवेत्। क्लियर् अस्ति, कारणम् इदानीं पर्यन्तं वयम् उपसर्जनमिति बहुव्रीहि समासमेव दृष्टवन्तः, तथा नास्ति, तत्पुरुषेपि भवति, तत्पुरुषेपि भवति। अत्यादयः क्रान्ताद्यर्थे द्वितीयया इत्यत्र अतिकेशशब्दः भवति। अतिकेशशब्दः तत्र गौणः अस्ति, केशशब्दः, केशान् अतिक्रान्ता इति अतिकेश, अतिकेशी, अतिकेश इति रूपद्वयं भवति तत्र। तर्हि तत्रापि उपसर्जनम् अस्ति, नास्ति इति न, केवलं बहुव्रीहि इत्यत्र एव इति न, तद् दर्शयितुमेव आचार्यः सत्वरं तत्र अतिकेशशब्दस्य उदाहरणं तत्र विग्रहवाक्येन सह तत्र उदाहरणं दत्तवान् इति। तर्हि अन्यथा किं भवति, उपसर्जनमिति श्रुते सति सत्वरं मनसि बहुव्रीहि समासः भवति। तर्हि तत्र किं भवितुमर्हति, बहुव्रीहेः अनुवृत्तिः अत्र सम्भवः अस्ति वा इति। कारणं तत्र घटकपदार्थः किमस्ति, उपसर्जनम् अस्ति, उपसर्जनमस्ति इति कृत्वा तत्र किं भवितुमर्हति, बहुव्रीहि इति। कारणं तदेव बालमनोरमायां पश्यतु, तत्र एतद् उक्तमस्ति, एकवारं पश्यन्तु भवन्तः, पश्यतु, स्वाङ्गादिति उपसर्जनात् असंयोगोपदादि स्वाङ्गादित्य पश्यतु, बहुव्रीहेः इति अनुवर्तमाने उपसर्जनग्रहणं किमर्थम् इति आशङ्क्य परिहरति। तर्हि बहुव्रीहि अत्र उपसर्जनम् इति अस्ति,
सूत्रे उपसर्जनग्रहणस्य आवश्यकता एव नास्ति। अत्र पूर्वसूत्रे बहुव्रीहेः इति शब्दः अस्ति एव, तस्य अनुवृत्त्या कार्यं साधयितुं शक्यते। कारणम् उपसर्जनमिति बहुव्रीहौ एव भवति इति अस्माकं विचारः इति तथा अस्ति खलु। तर्हि बहुव्रीहे इति अनुवर्तमाने उपसर्जनग्रहणं पुनः किमर्थम् इति आशङ्क्य तत्र परिहरति। तस्य परिहाररूपेण तस्य आशङ्कां निवर्तयितुम् आचार्यः तत्र एतद् विग्रहवाक्येन सह उदाहरणं दत्तवान्। विग्रहवाक्येन सह केशान् अतिक्रान्ता, केशान् अतिक्रान्ता इति अतिकेशी इति तत्र उदाहरणम् अस्ति। केशान् अतिक्रान्ता इति अतिकेशी इति, अतिकेशी इति उदाहरणम्। अतिकेशी अतिकेश इति उदाहरणद्वयं तत्र दत्तमस्ति। वयं पश्यामः तत्र केशान् अतिक्रान्ता इति तत्र विग्रहवाक्यं किमस्ति तत्रैव दत्तमस्ति। केशान् अतिक्रान्ता, केशान् अतिक्रान्ता इत्यर्थे वार्तिकमस्ति। अत्यादयः क्रान्ताद्यर्थे द्वितीयया इति वार्तिकेन तत्र किं भवति, कः समासः, द्वितीया तत्पुरुषः, द्वितीया तत्पुरुषः समासः तत्र द्वितीया तत्पुरुषः समासः तत्र अस्ति। तर्हि अतिकेश, तर्हि इदानीं निमित्तानि तत्र सन्ति वा इति वयं पश्यामः। तानि निमित्तानि तत्र सन्ति वा इति वयं पश्यामः। तत्र किमस्ति, उपसर्जनमस्ति। केशान् अतिक्रान्ता इति केशशब्दस्य इदानीं गौणत्वम् आगतं। तत्र किमस्ति, केशान् अतिक्रान्ता इत्यत्र केशशब्दस्य गौणत्वमस्ति, उपसर्जनमस्ति इदानीम् अत्र। अनन्तरं पुनः किं किम् अत्र अतिकेश इति शब्दः, अतिकेश इति शब्दः अस्ति खलु। अतिकेश इति भवति चेत् वयं पश्यामः किं किम् अस्ति इति। अतिकेश, अतिकेश इति केशशब्दः अन्ते अस्ति, केशशब्दः अस्ति। केशः अङ्गविषयः अस्ति, स्वाङ्गविषयः अस्ति, स्वाङ्गविषयः अस्ति। केशः स्वाङ्गवाची अस्ति, स्वाङ्गात्। अनन्तरम् अत्र उपसर्जनमस्ति। अनन्तरं पुनः किं किम् इदानीं शकारात् पूर्ववर्णः अकारः अस्ति, एकारः अस्ति। शकारात् पूर्ववर्णः के इति अस्ति। के इति किं नास्ति, संयोगोपधः नास्ति, असंयोगोपधः अस्ति। कारणं तत्र शकारात् पूर्ववर्णः के इति अस्ति। के इति किं नास्ति, संयोगवर्णः नास्ति, हलवन्तरस्य योगः इति तत्र नास्ति। तर्हि किं किम् अभवत्, उपसर्जनात् तदस्ति, असंयोगोपधात्, असंयोगोपधम् उपसर्जनं यत्स्वाङ्गं तदन्तात् प्रातिपदिकात्। तत्र किं भवति, तदन्तात् अदन्तात् प्रातिपदिकात् वा नीष् इति सूत्रस्य अर्थः सिद्धान्तकौमुद्याम्। पश्यतु, असंयोगोपधम्, असंयोगोपधं दृष्टं अस्माभिः, उपसर्जनं दृष्टम् अस्माभिः, यत् स्वाङ्गं, स्वाङ्गवाची शब्दः, तदन्तात् एतावत् अन्ते भवति। अदन्तात् अकारान्त शब्दः अपि आवश्यकः। तादृश प्रातिपदिकात्, प्रातिपदिकलक्षणानि असंयोगोपधम्, उपसर्जनं, स्वाङ्गम्, अदन्तम् इति चत्वारि निमित्तानि सन्ति। चत्वारि निमित्तानि अत्र सन्ति। अत्र स्वाङ्गमस्ति, केश, असंयोगोपधमस्ति, उपसर्जनमस्ति, अनन्तरम् अकारान्तमस्ति। तर्हि एतावत् सर्वनिमित्तानि अत्र सन्ति इति कृत्वा विकल्पेन ङीष् भवति इति उक्तं। विकल्पेन ङीष् भवति। विकल्पेन ङीष् भवति चेत् तत्र किमस्ति, इ इति भवति। ङीष् भवति चेत् इ इति भवति, इ इति भवति। अतिकेश इ इति भवति। अतिकेश इ यस्येति च इति सूत्रेण तत्र पुनः अकारस्य लोपः, अतिकेश इति भवति। अतिकेश
इति तत्र भवति। तस्मात् अतिकेशी मिलित्वा अतिकेशी इति वैकल्पिकं रूपम्। अतिकेशी इति प्रातिपदिकं भवन्तः जानन्ति। सुप्रत्ययः, सुप्रत्ययस्य लोपे अतिकेशी इति। इति रूपं भवति। इति एकं रूपं भवति। अन्यथा किं भवति? अन्यथा यदा यदा विकल्पपक्षः अस्ति तर्हि ङीष् प्रत्यय अभावपक्षे अतिकेशशब्दात् टाप् प्रत्ययः भवति। टाप् प्रत्ययः भवति चेत् किं भवति? अतिकेशा इति प्रातिपदिकं भवति। अतिकेशा इति प्रातिपदिकं भवति। अतिकेशा इति स्थिते पुनः तत्रापि किं भवति? तत्रापि सुप्रत्ययस्य लोपे अतिकेशा इति रूपं भवति। तर्हि रूपद्वयम्। अतिकेशी इति एकं रूपम्, अतिकेशा इति अपरं रूपम्। अपरमेकम् उदाहरणं तत्र दत्तमस्ति। चंद्रमुखी चंद्रमुखा इति उदाहरणमस्ति। चंद्रमुखी चंद्रमुखा इति अग्रिमं द्वितीय उदाहरणम्। अत्र मुखशब्दः अस्ति। अत्र मुखशब्दः अस्ति, स्वाङ्कमस्ति। तत्र चंद्रमुखा इति तस्य चंद्र इव मुखं यस्याः सा इति अस्ति। चंद्रमुखी इति चंद्रः इव मुखं यस्याः सा इति तत्र समासः। चंद्रः इव मुखं यस्याः इति तत्र समासः। बहुव्रीहिसमासः अस्ति। अत्र बहुव्रीहिसमासः अस्ति। अत्र आशयः बहुव्रीहिसमासे न भवति इति नास्ति। समासस्य बहुव्रीहिसमासे एव भवति इति न करणीयं। तदर्थमेव बहुव्रीहेः तत्र वयम् अनुवृत्तिं न कृत्वा उपसर्जनमिति कृतवन्तः। इत्युक्ते बहुव्रीहिसमासे तु भवत्येव तेन। किमर्थं? तत्र उपसर्जनत्वम् अस्ति एव। तद् दर्शयितुमेव आचार्यः चंद्रमुखी इति शब्दं तत्र समासद्वयेपि भवति। तत्पुरुषेपि भवति, बहुव्रीहौ अपि भवति। उपसर्जनं यत्र यत्र भवति तत्र चंद्रमुखी चंद्रमुखा स्पष्टं। तत्र चंद्रः इव मुखं यस्याः इत्यर्थे तत्र समासः भवति अनेकवन्यपदार्थे इति। तर्हि चंद्रमुख इति प्रातिपदिकं भवति। तस्मात् ङीप् अन्यप्रक्रियाः भवन्तः जानन्ति। यस्य इति च इति अकारलोपः इत्यादिकं। तस्मात् पुनः तस्मात् चंद्रमुखी इति प्रातिपदिकं भवति। चंद्रमुखी इति प्रातिपदिकं भवति। तस्मात् सुप्रत्ययः भवति। सुप्रत्ययस्य लोपे चंद्रमुखी इति रूपं भवति। राइट? प्रथम एकवचने एवं यदि तत्र किं नास्ति चेत् ङीप् प्रत्ययाभावपक्षे चंद्रमुख अनन्तरं टाप् प्रत्ययः भवति। टाप् प्रत्ययः भवति चेत् किं भवति? एवं भवति। टाप् प्रत्ययः भवति चेत् सवर्णदीर्घे तत्र एवं प्रातिपदिकं भवति। चंद्रमुखा इति प्रातिपदिकं भवति। तस्मात् सुप्रत्ययः चंद्रमुखा इति भवति। एवं तत्र रूपद्वयं चंद्रमुखी चंद्रमुखा। एतयोः द्वयोः मध्ये भेदः नाम पूर्व उदाहरणं तु तत्पुरुषसमासः आसीत्। इदानीं द्वितीयम् उदाहरणं बहुव्रीहिसमासः अस्ति इति द्वयोः मध्ये भेदः। तर्हि इदानीं दलप्रयोजनं प्रतिपादयति। पदप्रयोजनं तत्र अस्ति। तत्र एवमस्ति। तत्र संयोगोपदशब्दस्य कः लाभः? किं प्रयोजनम्? अर्थात् यस्य शब्दस्य उभधायां सामान्यतः तत्र प्रयोगः न दृश्यते। तत्र ङीष् प्रत्ययः नास्ति। यदि लोके पश्यतु, प्रयोगानुसारं व्याकरणम् इति अस्ति खलु। प्रयोगानुसारं व्याकरणं। लोके एवं प्रयोगः नास्ति अथवा लोके भिन्नप्रकारेण प्रयोगः अस्ति इति कृत्वा व्याकरणनियमेषु तथा कृतमस्ति। अत्र शब्दः अस्ति एवं शब्दः अस्ति। पश्यतु, सुगुल्फा इति अस्ति। सु इति शोभनौ गुल्फौ यस्याः सा
पादान्तभागः गुल्फः इति। सुगुल्फा इति पदमस्ति। शोभनौ गुल्भौ यस्याः सा इति तत्र समासः। तत्र समासे सति तत्र किं भवति? सुगुल्भ शब्दः भवति स्त्रीलिङ्गे। सुगुल्भ शब्दः भवति। सुगुल्भ शब्दस्य पश्यतु तत्र किम् अन्तिमवर्णः कः? आकारः। अन्तिमवर्णः आकारः अस्ति। अन्तिमवर्णात् पूर्ववर्णः किमस्ति? ल्भ इति अस्ति। अर्थात् फ अस्ति, अनन्तरं तत्र किमस्ति? थकारः अपि अस्ति। तर्हि एतद्वयं तत्र भवति चेत् तत्र किम् अस्ति? तत्र संयोगः अस्ति। ल अनन्तरं फ इति संयोगः अस्ति। तर्हि तस्य अयं शब्दः अयं शब्दः संयोगोपधः अस्ति, अथवा इदं प्रातिपदिकं किमस्ति? संयोगोपधमस्ति। संयोगोपधमस्ति इति कारणेन तत्र किं न भवति? तत्र एतत् न भवेत्। किं विकल्पेन ईश् प्रत्ययः न भवेत्। ईश् प्रत्ययस्य एतत् नास्ति। तेन कारणेन तत्र मा भवतु इति कृत्वा तादृश उदाहरणेषु नास्ति लोके। तद् दर्शयितुमेव आचार्यः एतत् उदाहरणं तत्र दत्तवान्। तत्र एवं तदस्ति। अनन्तरम् अग्रे गच्छामः। अस्तु, अस्तु, तदा एवमस्ति। अग्रे गुल्भ सुगुल्फा इति। तर्हि स्पष्टता जाता। गुल्भशब्दस्य अर्थः मया उक्तः। यदा पादाग्रभागः एङ्कल् इत्युच्यते, सः भागः पादस्य तद् गुल्फ इत्युच्यते। तत्र एवमस्ति। अग्रे पुनः एवमस्ति। संयोगोपधातु सुगुल्फा इति अस्ति। तदनन्तरम् एकक्षणम्। संयोगोपधातु सुगुल्फा इति। उपसर्जनात् किम् इति? उपसर्जनात् इति किमर्थम् इति अग्रिमपदस्य प्रयोजनं प्रतिपादयति। तत्र बलप्रयोजनमस्ति। उपसर्जनं नास्ति, केवलं स्वाङ्गमस्ति, असंयोगोपधमस्ति। तर्हि तत्र ईश् प्रत्ययः न भवति। यदा उदाहरणं पश्यतु, शिखा इति उदाहरणम् अस्ति। शिखा इति, शिखा इत्यस्य तत्र किमस्ति? शिखा इति तत्र किमपि नास्ति, तत्र उपसर्जनवाची नास्ति, तत्र स्वाङ्गवाची अस्ति शिखा इति शब्दः। शिखा इति शब्दः किमस्ति? स्वाङ्गवाची अस्ति, असंयोग उपधमस्ति, परन्तु किं नास्ति? उपसर्जनं नास्ति। साक्षात् मुख्यार्थः अस्ति। शिखा इत्यस्य मुख्यार्थः अस्ति, उपसर्जनत्वं नास्ति। तर्हि तेन कारणेन एतादृशेभ्यः शब्देभ्यः ङीष् प्रत्ययः न भवेत् इति कृत्वा तत्र सूत्रे एतस्यापि तत्र किमस्ति? तत्रापि ङीष् प्रत्ययः न भवति। ङीष् प्रत्ययः न भवति। ङीष् प्रत्ययः न भवति चेत् शिखा इति भवति। तर्हि पश्यतु, अत्र कश्चन विषयः अस्ति चर्चनीयः। एतावत्पर्यन्तमस्ति। तर्हि उपसर्जनादिति दलप्रयोजनं शिखा इति अस्ति। यदा केचन जनाः सुशिखा अशिखा इत्यादि उदाहरणानि प्रतिपादयन्ति, तद् वस्तुतः योग्यं नास्ति प्रत्युदाहरणरूपेण। यदि शोभना शिखा यस्याः इति भवति चेत् सुशिखी इत्येव रूपं भवति। सुशिखी
सुशिखा इति रूपद्वयं भवति। सुशिखा सुशिखी इति रूपं भवति। यदि शोभना शिखा यस्याः इति गौणं भवति चेत् अस्तु नाम सः विषयः भिन्नः। इदानीं पश्यामः स्वाङ्गम् इति अस्ति। स्वाङ्गम् इति प्रयोगः कृतः सूत्रे। स्वाङ्गवाची शब्दाः भवेयुः स्वाङ्गवाची प्रातिपदिकात् इति उक्तम्। तर्हि स्वाङ्गं नाम किमस्ति इति प्रश्नः। स्वाङ्गं त्रिधा इति तस्य विवरणम्। एतत् बहु महत्त्वपूर्णमस्ति। यदा अत्र स्वाङ्गम् इत्यनेन किं किं गृह्यते इति महत्त्वपूर्णमस्ति। अङ्गवाचकशब्देन स्व अवयवम् इत्यर्थे तत्र किं किं गृह्यते तस्य कारणमस्ति। एतस्य चर्चायाः एकं कारणं वदामि। सुकेशीरथ्या इति एकः प्रयोगः अस्ति। सुकेशीरथ्या यथा तत्र पश्यतु, अत्र अहम् उदाहरणं दर्शयामि। सुकेशी सुकेशारथ्या इति प्रयोगः अस्ति। अर्थात् यथेष्टं केशाः सन्ति तादृशी रथ्या। गली रथ्या इत्युक्ते गली। पश्यतु, गली तस्य रथ्या तस्याः केशाः न भवन्ति। मार्गस्य केशाः भवन्ति वा? न भवति। कुत्रचित् बार्बर् शाप् वा ब्यूटी पार्लर् वा भवति, तस्मात् केशाः बहिरागताः भवन्ति। तद् वायुना कुत्रचित् आगत्य रथ्यायाः पार्श्वे स्थितः अस्ति। यथेष्टं केशाः सन्ति। तर्हि सुकेशी सुकेशा रथ्या इति प्रयोगः भवति। परन्तु स्वाङ्ग इत्यस्य कथं तत्र लक्षणं भवति इति विषयः। तत्र स्वाङ्गत्वं कथं प्राप्नोति तस्य? कारणं रथ्या इति प्राणिविशेषः एव नास्ति। प्राणिविशेषः एव नास्ति। प्राणिनां तु तत्र केशाः भवन्ति। अत्र रथ्या इति मार्गवाचकशब्दः, गल्ली इति अस्ति, तस्य कुतः केशाः भवन्ति? तर्हि तत्र प्रयोगः अस्ति लोके सुकेशी सुकेशा इति। तर्हि तस्मात् एवं चिन्तनीयं भवति अस्माभिः। तर्हि स्वाङ्गलक्षणं करणीयं भवति। स्वाङ्गस्य लक्षणं करणीयं भवति। कम् अत्र वयं स्वाङ्गम् इति स्वीकुर्मः इति व्याकरणशास्त्रे इति तत् महत्त्वपूर्णमस्ति। तेन कारणेन आचार्यः इतः स्वाङ्गविषये प्रतिपादयति। स्वाङ्गं त्रिधा इति प्रतिपादयति। तत्र किमस्ति? प्रथमं प्रथमं लक्षणं वदति। अद्रवं मूर्तिमत् स्वाङ्गं प्राणिस्थम् अविकारजम् इति अस्ति। तत्र कानिचन लक्षणानि। अद्रवं मूर्तिमत् स्वाङ्गं प्राणिस्थम् अविकारजम् इति प्रथमम् उदाहरणं। तत्र किमस्ति? प्रथमलक्षणम् एतदस्ति। तत्र एवमस्ति। तत्र वस्तुतः बालमनोरमायाम् एका कारिका अस्ति। तस्य आधारेण एषा चर्चा अस्ति। अहं दर्शयामि महोदय। पश्यतु, एषा कारिका अस्ति। पश्यतु, अद्रवं मूर्तिमत् स्वाङ्गं प्राणिस्थम् अविकारजम् अतस्थं तत्र दृष्टं च तेन चेत् तथायुतम् इति भाष्ये त्रिधा निरुक्तं पारिभाषिकं स्वाङ्गमिव विवक्षितमित्यर्थः। एतद् भाष्यमस्ति। भाष्ये त्रिधा पारिभाषिकं स्वाङ्गमस्ति। त्रिधा तत्र निरुक्तं पारिभाषिकम् इति अस्ति। प्रथममस्ति अद्रवं मूर्तिमत् स्वाङ्गं प्राणिस्थम् अविकारजम् इति। द्वितीयमस्ति अतस्थं तत्र दृष्टं च। पुनः तृतीयमस्ति तेन चेत् तथा युतम् इति त्रिधा तत्र अस्ति। तदेकैकं वयं पश्यामः। अद्रवम् इति उक्तं। तत्र अद्रवम् इत्युक्ते यद् तरलता विषयः भवति। यदा द्रवविषयः, द्रवः अथवा द्रवति स्यन्दति इति द्रवः। स्यन्दति इति द्रवः। एवं द्रवलक्षणं किमस्ति? द्रवणं द्रवः अथवा द्रवति स्यन्दति इति द्रवः। अर्थात् स्यन्तनरहितं भवति स्वाङ्गं। यदि स्यन्दति द्रवति चेत् तद् स्वाङ्गं नास्ति। तेन यदा पश्यतु, उदाहरणाय तत्र प्रत्युदाहरणं पश्यतु।
सुस्वेदा इति अस्ति। सुस्वेदा काचित् महिला, तस्याः स्वेदः अस्ति बहु, तर्हि सुस्वेदा इति प्रयोगः तस्याः। तर्हि द्रवः अस्ति स्वेदः, स्वेदः तु जलरूपी अस्ति, द्रवः अस्ति, तर्हि द्रवः अस्ति चेत् तत् स्वाङ्गं नास्ति, शरीरात् आयाति। स्वेदः तु शरीरादेव आयाति, परन्तु तत् किं नास्ति, स्वाङ्गम् इति लक्षणे न अन्तर्भवति। शोभनः द्रवः इति घर्मादिजन्यः द्रवः, घर्मादिजन्यः द्रवः स्वेदः। तर्हि शोभनः द्रवः शारीरिकः जलप्रस्रवः इत्यर्थे तत्र प्रयोगः कृतः अस्ति। तत्र स्वेदः पसीना, तर्हि तादृश अर्थे सुस्वेद इति शब्दः। स्त्रीत्वविवक्षायां तर्हि तत्र ङीष् प्रत्ययः न भवति। सुस्वेदा इत्यत्र टाप् प्रत्ययः एव भवति, तत्र ङीष् प्रत्ययः न भवति। प्रत्युदाहरणमस्ति। किमर्थं ङीष् प्रत्ययः न भवति? तत्र स्वेदः अत्रत्य लक्षणानुसारं स्वेदः द्रवः अस्ति, द्रवः स्वाङ्गं नास्ति, अद्रवः अस्ति स्वाङ्गं। तर्हि स्वाङ्गलक्षणस्य प्रथमम् अद्रवः, तस्य प्रत्युदाहरणं सुस्वेदा। सुस्वेदा इत्यत्र ङीष् न भवति। किमर्थं? स्वेदशब्दः स्वाङ्गवाची न। इदानीं द्वितीयं लक्षणं किमस्ति? मूर्तिमत्। मूर्तिमत् इति उक्तम्। मूर्तिमत् इत्युक्ते मूर्तिस्वरूपं भवति, अर्थात् स्पर्शवद् द्रव्याणि इति। तत्र पृथिव्यप्तेजो वायु, सत्यं खलु? मूर्तिमत् द्रव्याणि अस्ति खलु? मूर्तिमत् द्रव्याणि इति मूर्तिमान्, मूर्तिमत् मूर्तिः, मूर्तिमत् मूर्तिः। अवयवसंयोगः भवति, तत्र अवयवसंयोगः भवति। अवयवसंयोगः सा अस्ति यस्य, तदर्थात् अवयवसंयोग पदार्थः भवति मूर्ति। अत्र अस्ति सर्वम् एतद्। आम्, विशेषणं पश्यतु, तत्र अस्ति मूर्तिः, अवयवसंयोगः अस्य अस्ति इति मूर्तिमत्। अवयवसंयोग असमवायिकारणं द्रव्यमिति यावत्। कारणं निश्चयेन द्रव्यं भवति चेत् अवयवसंयोगः तु भवति इति स्पष्टमस्ति। तेन किं भवति? तत्र मूर्तिस्वरूपं भवेत् तस्य। परन्तु अत्र पश्यतु, एकः अपरः शब्दः दत्तः अस्ति। तत्र सुज्ञाना इति एकः शब्दः। शोभनं ज्ञानम् अस्ति यस्याः इत्यर्थे सुज्ञाना इति शब्दः। पश्यतु, ज्ञानं मूर्तिमदस्ति वा? ज्ञानं मूर्तिमत् नास्ति। ज्ञानस्य अवयवसंयोगः न भवति। ज्ञानं तु स्प्रष्टुं न शक्नोति, ज्ञानं तु द्रष्टुं न शक्नोति, ज्ञानं तु श्रोतुं न शक्नोति, ज्ञानं तु स्पष्टं किमपि न भवति। तेन कारणेन अवयवसंयोगः इति तु नास्ति। अवयवसंयोगः कुत्र भवति? पृथिव्यप् तेजो वायु, चतुर्षु स्थानेषु भवति। पृथिवी, अप्, तेजः, वायु, चतुर्षु स्थानेषु एव अवयवसंयोगः भवति। अन्यत्र अवयवसंयोगः न भवति। ज्ञानमिति तत्र अवयवसंयोगः न भवति। अवयवसंयोगः न भवति इति कृत्वा तद् मूर्तिमत् नास्ति। मूर्तिमत् नास्ति इति कृत्वा स्वाङ्गं न इति कृत्वा सुज्ञान, सुज्ञान शब्द इति पदे इति प्रातिपदिके ज्ञानशब्दः स्वाङ्गं नास्ति। स्वाङ्गं नास्ति इति कृत्वा ततः ङीष् प्रत्ययः न भवति। सुज्ञाना इति तत्र रूपं भवति। एतदपि प्रत्युदाहरणम् अस्ति। एतत् सुज्ञाना इति भवति। सुज्ञानी इति प्रयोगः न भवति। किमर्थं? ज्ञान स्वाङ्गवाची शब्दः नास्ति। अग्रे गच्छामः वयं। पुनः तत्र किमस्ति? प्राणिस्थं भवति स्वाङ्गं। प्राणिस्थं भवति स्वाङ्गं। प्राणिनि वर्तमानः भवति इति स्वाङ्गमिति अस्ति। तत्र पश्यतु, प्राणिनि प्राणवति जन्तौ विद्यमानं प्राणिस्थम्। इदानीं भवतां प्रथमः प्रश्नः भवन्तः कर्तुम् अर्हन्ति, तर्हि रथ्या इत्यत्र कथम् अभवत् इति। रथ्या केशी, तत्र सुकेशी रथ्या इति प्रयोगः कथं भवति इति तस्य अपरलक्षणम् अहम् अग्रे वदामि। तस्य अस्ति अग्रे। इदानीं भवन्तः जानन्तु,
यद् स्वाङ्गमिति प्राणिस्थं भवेत्, प्राणिनि वर्तमानं भवेत्, प्राणिनि प्राणवति जन्तौ विद्यमानं प्राणिस्थम् इति अस्ति। तादृशमेव प्राणिस्थम् अङ्गं भवति। तत्र पश्यतु, एकं प्रत्युदाहरणं पश्यामः। तत्र अवयववाची शब्दः अस्ति, परन्तु तद् अत्र न अन्तर्भवति। किमस्ति तत्र? सुमुखाशाला इति अस्ति। सुमुखाशाला, सुमुखाशाला इत्यत्र कथमस्ति? सुमुखाशाला इत्यत्र एवं दृश्यते। तत्र सुमुखाशाला इति तत्र कीदृशार्थः भवति? शाला अस्ति, काचित् शाला, तस्याः मुखं, मुखमित्युक्ते पुरोभागः, मुखमिति तत्र गृहस्य अथवा तस्य पुरोभागः भवति। सः भागः तत्र कीदृशमस्ति? बहु सुन्दरमस्ति, बहु सुन्दरमस्ति। तर्हि बहु सुन्दरमस्ति इति कृत्वा तर्हि सुमुखाशाला इत्युच्यते। मुखशब्दः यदा वयं वदामः खलु, यदा एलिवेशन् इत्यादिकं वयं वदामः खलु गृहस्य पुरतः भागः, तर्हि तद् मुखमित्येव उच्यते। परन्तु तत्र किं नास्ति? मुखम् इति अवयववाची शब्दः अस्ति, परन्तु तत् कुत्र भवति स्वाङ्गं? प्राणिनि वर्तमाने, प्राणिनि विद्यमाने सति स्वाङ्गं भवति। अत्र शाला अस्ति, शाला इति अप्राणी अस्ति, प्राणी नास्ति। तेन कारणेन अत्र किं नास्ति? अत्र मुखशब्दस्य स्वाङ्गत्वं नास्ति। एतदपि प्रत्युदाहरणमस्ति। तत्र किमस्ति? सुमुखी, तत्र एतद् सुमुखाशाला, पश्यतु अत्र शोभनं, शोभनं मुखम् इति अत्र मुखशब्दस्य प्रथमभागः इत्यर्थः, पुरोभागः, प्रथमभागः यस्याः सा इति तत्र सुमुखाशाला इति प्रयोगः भवति। सुमुखी इति प्रयोगः न भवति। यदि शोभनं मुखं यस्याः इति वदतु, शोभनं मुखं यस्याः इति सा सुमुखी भवति। सा सुमुखी वा सुमुखा भवति? सा सुमुखी वा सुमुखा भवति। परन्तु शाला अस्ति चेत् तत्र स्वाङ्गत्वं न भवति। तत्र तु सुमुखा इत्येव भवति, सुमुखी इति न भवति। तर्हि किं किम् अभवत्? तत्र द्रवत्वस्य उक्तम्, अद्रवं, मूर्तिमत्, स्वाङ्गं, प्राणिस्थम् अभवत्। तदनन्तरम् अविकारजम् इति अस्ति। अविकारजं रोगादिविकार अजन्यं च यत्तत्। यदि कस्यापि शरीरे रोगकारणेन कुत्रचित् स्वेल्लिङ्ग् आगतम् इति चिन्तयतु, तर्हि कुत्रचित् स्वेल्लिङ्ग् आगतं, तर्हि अत्र एकं गडु आगतमस्ति इति चिन्तयतु, अथवा कुत्रचित् एवं किञ्चित् आगतमस्ति, तर्हि तद् स्वाङ्गं नास्ति। किमर्थमिति? तत् पर्मनेण्ट् नास्ति, तद् रोगादिविकारजन्यमस्ति। तर्हि रोगादिविकारजन्यं यद् भवति शरीरे तदपि स्वाङ्गं नास्ति, तदपि स्वाङ्गं नास्ति। तत्र तदेव रोगादिविकार अजन्यं च इति। रोगादिविकारेण यद् न जायते, स्वयम् अस्ति, तादृशमेव स्वाङ्गं भवति। रोगादिविकार अजन्यं च यत् तद् प्रथमं स्वाङ्गम् इति। प्रथमस्वाङ्गं किं किम् उक्तम्? अद्रवं, मूर्तिमत्, प्राणिस्थम्, अविकारजम् इति उक्तम्। तस्य उदाहरणमस्ति तत्र सुशोभ इति अस्ति। सुशोभा इति अस्ति। सुशोभा, तत्र सुशोभा इति अस्ति। तत्र शोभः श्वयधुः यस्याः, स्वलि, सु अधिकः शोभनम् इति अर्थः न भवति। अत्र स्वल्लिङ्ग् कदापि शोभनं न भवति इति कृत्वा तत्र सु इत्यस्य अधिकः इत्यर्थः स्वीकरणीयः। तत्र अधिकः शोभः, शोभः इत्युक्ते श्वयधुः इति तस्य अर्थः। श्वयधुः इति स्वल्लिङ्ग्, यस्याः इति विग्रहवाक्यं। तर्हि तत्र सुशोभ शब्दः, सुशोभ शब्दे तत्र किमस्ति? शोभ इति रोगविकारजन्यमस्ति, रोगविकारजन्यमस्ति, रोगविकारजन्यमस्ति इति कृत्वा स्वाङ्गं नास्ति, स्वाङ्गं नास्ति। स्वाङ्गं नास्ति इति कृत्वा तत्रापि ङीष् प्रत्ययः न भवति, तत्रापि टाप् प्रत्ययः भवति। टाप् प्रत्ययः भूत्वा तत्रापि सुशोभा इति
प्रत्युदाहरणं तर्हि आहत्य एतेषाम् एकैकस्यापि एकैकं द्रवत्वात् इति तत्र प्रत्युदाहरणं दत्तं तत्र सुस्वेदा अद्रवम् इत्यस्य मूर्तिमत् इत्यस्य प्रत्युदाहरणं दत्तमस्ति सुज्ञाना तदनन्तरं पुनः तत्र कस्य अप्राणिस्थम् इत्यस्य उदाहरणं दत्तमस्ति तत्र अप्राणिस्थत्वाद् इति तत्र सुमुखाशाला तदनन्तरं गृहे वासः इति एवं भवति सर्वविधप्रकारध्वनिः भवति अत्र सुशोभा इति तत्र इति विकारजत्वम् इति अस्ति तत्र एतेन कारणेन तत्र सुशोभा इति तत्र प्रत्युदाहरणं तर्हि आहत्य सुस्वेदा सुज्ञाना सुमुखा सुशोभा इति एकैकस्य प्रत्युदाहरणानि तत्र दत्तानि सन्ति तर्हि एतत् प्रथमं लक्षणं स्वाङ्गलक्षणम् इदानीम् एतस्य द्वितीयं तृतीयं च लक्षणं वयम् अस्माकम् अग्रिमे वर्गे वयं पश्यामः इदानीं वयम् अत्र तिष्ठामः द्वितीयमस्ति अतस्थं तत्र दृष्टं च इति द्वितीयं तृतीयमस्ति तेन चेत् तथा युतम् वयं श्वः अस्माकम् आरम्भे एतेन लक्षणेन सह लक्षणविचारेण सह वयम् अस्माकम् अग्रिमवर्गस्य श्वः आरम्भं कुर्मः इदानीं वयं शान्तिमन्त्रेण अलङ्कुर्मः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः धन्यवादः